केन्द्रीय संस्कृत विश्वविद्यालयस्य मुक्त स्वाध्याय पीठस्य शृंगेरी स्वाध्याय केन्द्रस्य प्रस्तुतिः स्वाध्याय पाठः ध्वनिपाठः। या सृष्टिस्रष्टुराद्या वहति विधिवतं याः वीर्या च होत्री एते कालं विधत्तः श्रुतिविषयगुणा या स्थिता व्याप्य विश्वं प्राणिनः प्राणान्तः प्रत्यक्षाभिप्रपन्नस्तनभिर्वतोषा एतस्मिन् शुकोदर सुकुमारे नलिनीपत्रे नखैर्निक्षिप्तवर्णं कुरु। तदेव खलु अल चिन्तितं मया गीतवस्तु न खलु सन्निहितानि पुनर्लेखनसाधनानि। शकुन्तला कथयति, हल सखी मया गीतवस्तु चिन्तितं। गीतवस्तु लेखनार्थं गीतस्य यद् वस्तु अस्ति विषयः चिन्तितः। न खलु सन्निहितानि पुनर्लेखनसाधनानि। लेखनसाधनानि अत्र न वर्तन्ते। लेखनविषयस्तु वर्तते मनसि, लेखितुं साधनं पत्रं लेखनी इति लेखनसाधनम् अत्र न वर्तते। अतः लेखनसाधनानि न खलु अत्र सन्निहितानि। तदा प्रियंवदा कथयति, एतस्मिन् शुकोदरसुकुमारे नलिनीपत्रे नखैः निक्षिप्तवर्णं कुरु। पत्रं नास्ति, लेखनी नास्ति इति न चिन्तय। अत्र नलिनीपत्रमस्ति। नलिनीपत्रं शुकोदरसुकुमारमस्ति। शुकस्य उदरभागः यथा सुकुमारः कोमलः, तथा सुकोमल नलिनीपत्रमस्ति। कोमलत्वम् अनुरागद्योतकं भवति। एवं तादृश नलिनीपत्रे लेखनिका नखैः एव लेखनम्। अक्षराणि नलिनीपत्रे हरिद्वर्णीये नलिनीपत्रे अक्षराणि निक्षिप नखद्वारा इति। शकुन्तला यथोक्तं रूपयित्वा, तथैव प्रियंवदा यथा वदति तथा कृत्वा। हल शृणुतम् इदानीं संगतार्थं न वेति, लिखितं सम्यगस्ति वा न वा इति एकवारं ज्ञातुं शृणुतं द्विवचनं युवां शृणुतम् अनसूया प्रियंवदा च वर्तेते। अतः मया लिखितमस्ति शृणुतं, तत् संगतार्थं वा न वा, अभिप्रायः वाक्ये आगतो वा न वा इति ज्ञातुम् एकवारं शृणुतम्। अवहिते स्वः एकाग्रचित्ते स्वः सिद्धे स्वः। अवहिते स्वः सिद्धे स्वः श्रोतुं सिद्धे स्वः इति शकुन्तलां प्रति अनसूया प्रियंवदा च कथयतः। शकुन्तला इदानीं लिखितं गीतं पद्यं वाचयति। किमस्ति तत् पद्यं? तव न जाने हृदयं मम पुनः कामो दिवापि रात्रावपि निर्घृणतपति बलीयस्त्वयि वृत्तमनोरथान्यङ्गानि। तव न जाने हृदयं मम पुनः कामः दिवा अपि रात्रौ अपि निर्घृणतपति बलीयः त्वयि वृत्तमनोरथानि अंगानि।
कथमन्वयः? तव हृदयं न जाने मम पुनः कामः दिवापि रात्रावपि वृत्तमनोरथान्यङ्गानि त्वयि वृत्तमनोरथान्यङ्गानि बलीयः तपति। पुनः कथयामि। हे निर्घृण, तव हृदयं न जाने मम पुनः दिवापि रात्रावपि कामः त्वयि वृत्तमनोरथानि अङ्गानि बलीयः तपति। एवं खलु? एवमस्ति वा? तत्र अन्यथा लिखितं वा? अन्वयः कथं लिखितः भो कल्याण? तव हृदयं न जाने त्वयि वृत्तमनोरथानि मम अङ्गानि कामः पुनः दिवापि रात्रौपि बलीयस्तपति। बलीयस्तपति समानं। तत्र पदानि इतस्ततः जातानि चेदपि तत्र अर्थनिरूपणे साम्यमस्ति। हे निर्घृण, निर्घृण दयारहित, तव हृदयं न जाने, तव हृदयं कीदृशम् इति अहं न जाने, किन्तु मम हृदयं न जाने काकुः। मम हृदयं तु जाने एव। मम हृदयं जाने। कथमस्ति? सः कामः दिवापि रात्रावपि अहर्निशं सदा सततं सर्वदा त्वयि वृत्तमनोरथानि अङ्गानि, त्वयि दृश्यन्ते वृत्तजात मनोरथानि अभिलाषयुक्तानि अङ्गानि अवयवान् बलीयः बलवत्तया तपति संतापयति। पुनरुच्यते। हे निर्घृण दयारहित, तव हृदयं न जाने, तव हृदयं कीदृशम् अस्ति इति अहं न जानामि, किन्तु मम हृदयं तु जानामि। मम हृदयं न जाने इति काकुं स्वीकृत्य मम हृदयं तु जानामि इति पुनः न जाने इति उभयत्र अन्वयं स्वीकृत्य अर्थं विवृत्य अग्रे गन्तव्यं। मम हृदयं न जाने, जाने कीदृशम् अस्ति इति चेत् कामः उन्मथः दिवापि रात्रौ अपि, दिवा दिवसः, दिवसे रात्रौ निशि अपि त्वयि वृत्तमनोरथानि अङ्गानि, तव अथवा त्वयि दृश्यन्ते जात अभिलाषयुक्तानि अङ्गानि अवयवान् तपति, बलीयः तपति, बलवत्तया अत्यन्तं तपति तापयति। तर्हि मन्मथः किं करोति? मम अङ्गानि निरन्तरं तापयति। कीदृशानि अङ्गानि? अथवा त्वयि अभिलषितानि, तव अभिलाषयुक्तानि अङ्गानि। मम अवयवाः त्वामिच्छन्ति, तादृशानि अङ्गानि मन्मथः अनवरतं तापयति। भवान् भवतः हृदयं कीदृशमस्ति इति अहं न जानामि। कुतः? भवांस्तु क्षत्रियः, भवतः हृदयं निर्भेद्यं भवति। कवचकुण्डलादिधारणेन हृदयं निर्भेद्यं भवति। अतः मम अनुरागः भवतः हृदयं प्रति गतो वा न वा न जाने, अहं न जानामि। कठोरः भवति क्षत्रियः, शत्रूणां दमने एव चिन्तनशीलः सन्
कठोरहृदयो भवति, अतः न जाने भवतः हृदयं कीदृशम् इति। मम तु मन्मथः अहर्निशं तापयन् अस्ति माम् इत्युक्ते मम शरीरावयवान् तापयति, बलवत्तया तापयति, अत्यन्तं अत्यर्थं तापयति, अधिकतया तापयति इति प्रेमपत्रसारः। शकुन्तलया लिखितमिदं प्रेमपत्रं, तत्र इदं लिखितं मम अहं सर्वात्मना भवन्तम् इच्छामि, तादृशं मां मन्मथः निरन्तरं तापयन् अस्ति, अतः मन्मथपीडया बाधिता अहम् इति अत्र अर्थः। राजा सहसा उपसृत्य एतद् वचनं सखीभ्यां प्रति सख्योः कृते इदं लिखितं वाचितमस्ति शकुन्तलया। दुष्यन्तोऽपि पार्श्वस्थः श्रुतवान्, पादपान्तरितः। श्रुत्वा सः तत्र स्थातुमेव न शक्तः, झटिति शकुन्तलाम् उपसृत्य शकुन्तलायाः निकटमागतः, समीपमागतः, आगत्य कथयति शकुन्तलां, तपति तनुगात्री मदनस्त्वामनिशं मां पुनर्दहत्येव, ग्लपयति यथा शशाङ्कं न तथा हि कुमुद्वतीं दिवसः। तपति तनुगात्री मदनः त्वाम् अनिशं मां पुनः दहति एव, ग्लपयति यथा शशाङ्कं न तथा हि कुमुद्वतीं दिवसः। अन्वय कथं? तनुगात्री मदनः त्वाम् अनिशं तपति मां पुनः दहत्येव, दिवसः यथा शशाङ्कं ग्लपयति तथा कुमुद्वतीं न। पुनरुच्यते अन्वयः, तनुगात्री मदनः त्वाम् अनिशं तपति मां पुनः दहत्येव हि दिवसः यथा शशाङ्कं ग्लपयति तथा कुमुद्वतीं न। कः अर्थः अस्य? हे तनुगात्री कृशाङ्गी शकुन्तले, मदनः त्वाम् अनिशं तपति, हृदयं तव न जाने मम कामः दिवा रात्रौ च तपति इति उक्तवती खलु। तदर्थं कथयति, तच्छ्रुत्वा कथयति राजा, हे कृशाङ्गी मदनः त्वाम् अनिशं तपति। मदनः मन्मथः कामः त्वां शकुन्तलाम् अनिशं निरन्तरम्, अनिशम् इत्युक्ते सर्वदा निरन्तरं, तपति, तपति नाम पीडयति, मां पुनः नन्नನ್ನಾದರೋ मां पुनः दहत्येव, त्वां तपति मां दहत्येव। हि यतो हि दिवसः दिनं शशाङ्कं यथा ग्लपयति, दिवसः चन्द्रं यथा आयासी करोति तथा कुमुद्वतीं न आयासी करोति, न ग्लपयति। दिवसः दिवसकाले चन्द्रः न दृश्यते एव, तर्हि चन्द्रस्य प्रकाशः यथा न दृश्येत तथा पीडां जनयति, बाधते दिवसः खलु। चन्द्रस्य शशाङ्कं ग्लपयति,
कुमुद्वतीं कुमुद्वतीं न ग्लपयति दिवसः ग्लपयति वा कुमुद्वती इत्युक्ते पद्मविशेषः तथा कुमुद्वतीं न पीडयति इत्यर्थः दिवसः कुमुद्वतीं न पीडयति अत्र शशाङ्कस्थाने दुष्यन्तः कुमुद्वतीस्थाने शकुन्तला अवगतं तद् दृष्टान्तत्वेन उक्तमस्ति अतः मदनः त्वां पीडयति मामपि पीडयति किन्तु अनयोर्मध्ये पीडाधिक्यं मम एव आवाम् उभावपि पीडयति मदनः किन्तु आवयोर्मध्ये पीडाधिक्यं त्वदपेक्षया मम मदनपीडा मदनबाधा मदनज्वरः अधिकः अस्ति इति मन्यताम् इति तस्य कथनस्य आशयः प्रेमपत्रस्य उत्तरमपि आगतं झटिति सर्वं फास्ट् अस्ति भो वाट्साप् मध्ये यथा वेगेन भवति तद्वत् झटिति सः बहु विचारं कृत्वा श्वः वदामि तपति तनुगात्री तव निरन्तरं तव मदनः त्वां तपति मां तु दहत्येव सख्योः सन्तोषः जातः राज्ञः दुष्यन्तस्य वचनं श्रुत्वा सहर्षं स्वागतम् अविलम्बिनो मनोरथस्य दर्शति मनोरथस्य अविलम्बिनः मनोरथस्य स्वागतं विलम्बं विना मनोरथः पूर्णस्य मनोरथस्य स्वागतम् अत्र मनोरथः इत्युक्ते मनोरथविशिष्टः दुष्यन्तः केवलम् उपमानमात्रम् उक्तम् अतिशयोक्त्यलङ्कारः मनोरथविशिष्टस्य तव स्वागतम् इति वक्तव्ये मनोरथस्य तव स्वागतम् इति अतिशयोक्त्यलङ्कारः मनोरथः कीदृशः अविलम्बी मनोरथः विलम्बं विना झटिति उक्तवान् अतः सख्योः हर्षो जातः राजा कथयति अलमलम् आयासेन संदष्टकुसुमशयनान्या शुक्लान्त बिसभङ्गसुरभीणि गुरुपरितापानि न ते गात्राणि उपचारमर्हन्ति आयासः न स्वीकरणीयः आयासेन अलम् अत्यन्तम् आयासिता असि आयासेन अलम् इति वदन् संदष्टकुसुमशयनानि आशुक्लान्तबिसभङ्गसुरभीणि गुरुपरितापानि न ते गात्राणि उपचारमर्हन्ति ते गात्राणि उपचारं नार्हन्ति ते गात्राणि उपचारं नार्हन्ति कीदृशानि गात्राणि संदष्टकुसुमशयनानि आशुक्लान्तबिसभङ्गसुरभीणि आशुक्लान्तबिसभङ्गसुरभीणि गुरुपरितापानि ते गात्राणि उपचारं नार्हन्ति इति अन्वयः तव गात्राणाम् उपचारः चिकित्सा
कोमलगात्राणि एतादृश उपचारस्थितिं न प्राप्नुयुः, उपचारं नार्हन्ति। इदानीं कीदृशानि गात्राणि जातानि? सन्दष्टकुसुमशयनानि, सन्दष्टकुसुमशयनानि, कुसुमशयनानि स्वात्मना सहैव उत्तिष्ठन्ति। कुसुमशयने शयितवती, उत्थानकाले तद् शयनमपि संलग्नं भवति। सन्दष्टकुसुमशयनानि तव गात्राणि, आशु क्लान्तबिसपङ्गसुरभेणी। पुनः शरीरस्पर्शमात्रेणैव बिसतन्तूनि म्लानानि भवन्ति, बिसतन्तवः म्लानाः भवन्ति। तथा शरीरस्य तापः, शरीरतापाधिक्यात् किं भवति? शय्यायां बिसतन्तवः शरीरतापावरोधनाय, तापदूरीकरणाय स्थापिताः बिसतन्तवः क्षणाभ्यन्तरे, शरीरस्पर्शवशात् क्षणाभ्यन्तरे एव क्लान्ताः भवन्ति, म्लानाः भवन्ति। गुरुपरितापानि गात्राणि, गुरु इत्युक्ते बहु इत्यर्थः, बहु परितापयुक्तानि। गुरवः परितापाः येषां तानि गुरुपरितापानि, तो येषु तानि, येषु गात्रेषु अवयवेषु अधिकतापाः वर्तन्ते, तादृश गुरुतापानि गात्राणि उपचारं नार्हन्ति इति राजा अकथयत्। राजा एतदुक्त्वा किम् अनन्तरम् अनसूया, इतः शिलातलैकदेशमलङ्करोतु वयस्यः। तत्र एकं स्थानं निर्दिश्य अनसूया कथयति, अत्र उपविश इति राजानम् उपवेशयति। कुत्र? शिलातले, शिलापट्टके राजा उपविशति। शकुन्तला सलज्जा तिष्ठति। प्रियं वद, द्वयोर्ननु युवयोरन्योन्यानुरागः प्रत्यक्षः, सखी स्नेहो मां पुनरुक्तवादिनीं करोति। इदानीं द्वयोः युवयोः अनुरागः परस्परं वर्तते इति तु प्रत्यक्षप्रमाणेनैव ज्ञातमस्ति। सखी स्नेहः मां पुनरुक्तवादिनीं करोति। किन्तु सखी स्नेहः, अस्यां शकुन्तलायां विद्यमानः मम स्नेहः मां पुनरुक्तवादिनीं करोति। पुनरुक्तवादिनीं करोति इत्युक्ते यद्यपि द्वयोः युवयोः स्नेहः परस्परम् अनुरागः अस्ति इति निश्चयः, तथापि अहं पृच्छामि, शकुन्तलां त्वां भवान् परिणयति वा इति पृच्छामि। किमर्थं? सखी स्नेहवशात् इतोपि कन्फर्म् कर्तुम्। अतः मां पुनरुक्तवादिनीं करोति। पुनरुक्तवादिनीम् इत्युक्ते एकवारं ज्ञातस्य विषयस्यैव पुनः पृच्छा क्रियते चेत् पुनरुक्तवद् भवति। अतः पुनरुक्तवादिनीं मां करोति। राजा कथयति, भद्रे न एतदपरिहार्यम्, अवश्यं प्रष्टुं शक्यते, विवक्षितं हि अनुक्तम् अनुतापं जनयति। अंडर्लैन्। यत्किमपि वक्तव्यम् इति मनसि इच्छा भवति चेत् तद् वक्तव्यं नोच्यते चेत् ಅಂತಃ ತಾಪಂ ಜನಯತಿ. ಏನಾದರೂ ಹೇಳಬೇಕು ಅಂತ ಅಂದ್ಕೊಂಡಿದ್ದೋ ಹೇಳಲಿಕ್ಕಾಗಲಿಲ್ಲ ಅಥವಾ ಹೇಳಲಿಲ್ಲ ಅಂತಂದರೆ ಅದು ಒಳಗೆ ಸುಡ್ತಾ ಇರ್ತದೆ. कुछ भी अगर कहना चाहते हैं, कहना चाह कर उसको बिना कह के अंदर ही छुपाएंगे तो वो अंदर ही क्या करता है, अपने आप गर्म हो जाता है। इसलिए उसको कह देना है, जो भी बात कहनी है कह देना है। अतः राजा कथयति प्रियंवदां प्रति, किमपि वक्तव्यमिति अभिप्रायेण भवत्या उक्तं खलु मां पुनरुक्तवादिनीं करोति इति। अवश्यम् एतत् अपरिहार्यं, विना कथयित्वा न स्थातव्यम्।
अवश्यं कथनीयमेव। किमर्थम्? अनुक्तम् अनुतान्तरः अन्तः अनुतापं जनयति। अनुक्तम् अनुतापं जनयति, विवक्षितम् अनुक्तम् अन्तः तापं जनयति इति सन्दर्भार्थम् इदं वाक्यं पृच्छ्यते। प्रियंवदा कथयति, आपन्नस्य विषयनिवासिनो जनस्य आर्तिहरेण राज्ञा भवितव्यम् इत्येषः युष्माकं धर्मः। क्षत्रियधर्मः कः अस्ति? यः आपन्नः अस्ति, आपदि वर्तमानः अस्ति, तस्य आपन्निवारणं, तस्य आर्तिहरणं, दुःखनिवारणं युष्माकं धर्मः, क्षत्रियस्य धर्मः। क्षतात् किरत्रायते इति क्षत्रियः। यः आपदि अस्ति, कष्टे मग्नः अस्ति, तस्य कष्टनिवारणमेव क्षत्रियस्य धर्मः। शकुन्तला इदानीं कष्टे निमग्ना अस्ति, तस्याः कष्टस्य निवारणं तव धर्मः इति अभिप्रायेण आपन्नस्य विषयनिवासिनः जनस्य आर्तिहरेण, आर्तिः दुःखं, दुःखहरेण राज्ञा, आर्तिहरः आर्तिं हरति इति आर्तिहरः, आर्तिहरः राजा भवति, आर्तिहरेण राज्ञा भवितव्यम्, आर्तिहरेण भवितव्यं राज्ञा इति एषः युष्माकं धर्मः। राजा नास्मात् परम्, आम् अस्मात् परं धर्मः न वर्तते, क्षत्रियाणाम् अस्माकम् अयमेव परमधर्मः। प्रजानुरञ्जनात् राजा इत्युच्यते। प्रजानां दुःखशमनमेव मुख्यः धर्मः भवति क्षत्रियाणाम्। अतः अस्मात् परो धर्मो नास्ति। प्रियं वद, तेन हि अयम् आवयोः प्रियसखी, तेन हि इयम् आवयोः प्रियसखी त्वामुद्दिश्य इदम् अवस्थान्तरं भगवता मदनेन आरोपिता, तदर्हसि अभ्युपपत्या जीवितं तस्या अवलम्बितुं। तर्हि पीडितस्य पीडानिवारणमेव भवतः परमो धर्मः। तर्हि उच्यते, इयम् आवयोः प्रियसखी शकुन्तला त्वामुद्दिश्य, त्वदर्थमेव इयम् एतादृशीम् अवस्थां प्राप्नोत्, भगवता मदनेन आरोपिता अस्ति। भगवान् मदनः कामः एतादृशीम् अवस्थां प्रापितवान् अस्याः। किमर्थं? त्वामुद्दिश्यैव। अतः एतादृश अवस्थायाः मूलं कारणं त्वमेव। तस्मात् अर्हसि किं? तस्याः अभ्युपपत्या जीवितम् अवलम्बितुम्। अभ्युपपत्या ग्रहणेन, तस्याः ग्रहणेन जीवितम् अवलम्बितुं। जीवितुम् अवलम्बितुम् इत्युक्ते जीवितम् आश्रयितुं, तस्याः अभ्युपपत्या स्वीकारेण जीवितम् आश्रयितुं, शकुन्तलायाः जीवितस्य आश्रयं दातुं त्वम् अर्हसि। राजा भद्रे साधारणोऽयं प्रणयः। अंडर्लैन्, साधारणोऽयं प्रणयः। साधारणोऽयं प्रणयः, उभयसाधारणोऽयं प्रणयः। शकुन्तला मात्रं केवलं शकुन्तला एव मम विषये एतादृशीं पीडाम् अनुभवति इति न चिन्तयतु। शकुन्तलामुद्दिश्य अहमपि एतादृशीं पीडाम् अनुभवामि। अतः अयं प्रणयः उभयसाधारणः। साधारणः इत्युक्ते उभयसाधारणः इति। तस्याः मयि यथा अनुरागः तथैव ममापि तस्याम् अनुरागः इति अयं प्रणयः अनुरागः उभयसाधारणः। सर्वथा अनुगृहीतोऽस्मि। शकुन्तला प्रियं वदाम् अवलोक्य हला किम् अन्तःपुरविरहपर्युत्सुकस्य राजर्षेः उपरोधेन। शकुन्तला किञ्चित् एवं भाषते,
ಅಂತಃಪುರ ವಿರಹ ಪರ್ಯುತ್ಸುಕಸ್ಯ ರಾಜರ್ಷೇಃ ಉಪರೋಧೇನ ಕಿಂ. ಅಂತಃಪುರಂ ನಾಮ ಸ್ತ್ರಿಯಃ राज्ञः वासः इति न. अन्तःपुरशब्दस्य वासः राज्ञीनां आवासः इति एकः अर्थः. राज्ञः अपि अन्तःपुरशब्देन उच्यन्ते. राज्ञः अत्र अन्तःपुरशब्दस्य राज्ञः ರಾಣಿಯಂದಿರು ಅಂತ ಅರ್ಥ ಇಲ್ಲಿ ಅಂತಃಪುರಶಬ್ದಕ್ಕೆ. ರಾಣಿಯರ ವಿರಹದಿಂದ ಪರಿತಪಿಸುತ್ತಿರುವಂತಹ ರಾಜನನ್ನು ಯಾಕೆ ಇಂತಹ ಮಾತಿನಿಂದ ತಡಿತಾ ಇದ್ದೀಯ? ರಾಜ್ಞಃ ಆತ್ಮನಿ ವಿದ್ಯಮಾನಸ್ಯ ಅನುರಾಗಸ್ಯ ಸ್ಪಷ್ಟತಾರ್ಥಂ ಶಕುಂತಲಾ ಪೃಚ್ಛತಿ ಅರೇ ಅಂತಃಪುರ ಸ್ತ್ರೀಣಾಂ ವಿರಹೇಣ ತಪ್ತಃ ಅಸ್ತಿ ಬಹುಕಾಲಾತ್ ಅತ್ರ ಅಸ್ತಿ ಖಲು ಅತಃ ಅಂತಃಪುರಸ್ತ್ರೀ ವಿರಹ ಪರಿತಪ್ತಃ ಅಯಂ ಕಿಮರ್ಥಂ ಏತಾದೃಶ ವಚನೇನ ಅತ್ರ ಅವರುದ್ಧ್ಯತೆ ಇತಿ. ಅಂತಃಪುರ ವಿರಹ ಪರ್ಯುತ್ಸುಕಸ್ಯ ರಾಜರ್ಷೇಃ ಉಪರೋಧೇನ ಕಿಂ ಫಲಂ ತಾದೃಶಸ್ಯ ರಾಜರ್ಷೇಃ ಇತಿ ಪ್ರಕಾರಾಂತರೇಣ ಆತ್ಮನಿ ವಿದ್ಯಮಾನಸ್ಯ ರಾಜ್ಞಃ ಅನುರಾಗಸ್ಯ ಸ್ಪಷ್ಟಪ್ರತಿಪತ್ಯರ್ಥಂ ಏವಂ ಕಥಯತಿ. ತದಾ ರಾಜ ಕಿಂ ವದೇತ್? ಕಿಂ ವದಸಿ? ಇದಂ ಅನನ್ಯಪರಾಯಣಮನ್ಯಥಾ ಹೃದಯ ಸನ್ನಿಹಿತೆ ಹೃದಯಂ ಮಮ ಯದಿ ಸಮರ್ಥಯಸೆ ಮದಿರೇಕ್ಷಣೆ ಮದನ ಬಾಣ ಹತೋಸ್ಮಿ ಹತಃ ಪುನಃ. ಇದಂ ಅನನ್ಯಪರಾಯಣಂ ಅನ್ಯಥಾ ಹೃದಯ ಸನ್ನಿಹಿತೆ ಹೃದಯಂ ಮಮ ಯದಿ ಸಮರ್ಥಯಸೆ ಮದಿರೇಕ್ಷಣೆ ಮದನಬಾಣ ಹತಃ ಅಸ್ಮಿ ಹತಃ ಪುನಃ. ಇದಂ ಅನನ್ಯಪರಾಯಣಂ ಹೃದಯ ಮಮ ಹೃದಯಂ. ಇದಂ ಅನನ್ಯಪರಾಯಣಂ ಮಮ ಹೃದಯಂ. ತ್ವಾಮಂತರ ಅನ್ಯಪರಾಯಣಂ ನ ಕರೋತಿ, ಅನ್ಯಸ್ಯಾಹ ಚಿಂತನಂ ನ ಕರೋತಿ. ತಾದೃಶಂ ಮಮ ಹೃದಯ. ಅಹಂ ತ್ವಾಮೇವ ಚಿಂತಯನ್ನಸ್ಮಿ. ಜನ್ಮಪ್ರವೃತ್ತಿ ಅನ್ಯಾಹ ಸ್ಮೃತಾಃ ಅನ್ಯಾಹ ಚಿಂತಿತಾಃ ಕಿಂತು ತವ ವಿಲೋಕನಾತ್ ಪರಂ ಅನನ್ಯಪರಾಯಣಃ ಅಸ್ಮಿ ಅಹಂ. ಅನ್ಯಪರಾಯಣಃ ನಾಸ್ಮಿ. ಪರಾಯಣ ನಾಮ ಚಿಂತನಪರಃ ಇತಿ. ಅನ್ಯಚಿಂತನಪರೋ ನಾಸ್ಮಿ. ಅನನ್ಯಪರಾಯಣಂ ಮೇ ಹೃದಯಂ. ಹೇ ಮದಿರೇಕ್ಷಣೆ ಯದಿ ಸಮರ್ಥಯಸೆ ಅಮಂ ವಿಚಾರಂ ಅಂಗೀಕರೋಷಿ ತರ್ಹಿ ಅಂಗೀಕುರುಷ್ವ. ಮದನಬಾಣ ಹತಃ ಏತಾದೃಶತವ ವಚನೇನ ಪುನಃ ಹತೋಸ್ಮಿ. ಮದನಬಾಣೇನೈವ ಹತೋಸ್ಮಿ. ಪುನಃ ತ್ವಂ ಏತಾದೃಶಂ ವದಸಿ ತವ ವಚನೇನ ಪುನರ್ಹತೋಸ್ಮಿ ಇತಿ ಕಥಿತವತಿ. ಏತದ್ ಪುನಃ ಅಗ್ರಿಮಕಕ್ಷಾಯಾಂ ಪರಿಶೀಲಯಾಮಃ. ವಿರಹತಾಪಃ ಮಹಾನ್ ವರ್ತತೆ ಉಭಯೋರಪಿ. ಅಸ್ತು ಏತಾವತಾ. शुभवरद भाषा संस्कृतं भुवन भाषा संस्कृतं भवन भाषा संस्कृतं भरत भुवि परिलसित काव्य